सत्यधर्मपरायणः अभिप्रायप्रियाघोरप्रियपृथ्वीतिवर्धनः विहाय सकतिर्ज्योतिर्सुरुचिर्हुतभुग्विभुः रविर्विरोचनः सूर्यः सविता रविलोचनः अनन्तो हुतभुग्भोक्ता सुखदो नैकजोग्रजः अनिर्विण्णसूर्यशासनः शब्दादिकः शब्दसः शिशिरः शर्वरीकरः अक्रूरप्रेषदो दक्षो दक्षिणक्षमिणाम्बरः विद्वत्तमो भीतभयः पुण्यश्रवशो दिशः अनादिर्भुर्भुवो लक्ष्मी सुवीरो रुचिराङ्गदः जननो जनजन्मादिर्भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पः सप्रजागरः पूर्वसत्पदाचार प्राणप्रणवप्रणः प्रमाणं प्राणनिलय प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मभवस्वस्थरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृद्यज्ञभृद्यज्ञी यज्ञभृग्यज्ञसाधनः यज्ञाङ्गकृद्यज्ञगुह्यमन्नमन्नादेव च आत्मयोनि स्वयं जातो वैखानः सामगायनः देवकी नन्दनः स्रष्टा यदेशः पापनाशनः शङ्खभृङ्गन्तप्रहरणायुधो नमैते। दत्त